సేవా సంకల్పం చెప్పబడుతుంది. అందరూ శ్రద్ధగా సంకల్పాన్ని పలకండి. శ్రీహకాంతాయ కళ్యాణ నిథయే నిథయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం येन सूत्रितं तस्मै समस्त वेदार्थ विदे विखनसे नमः शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये श्री गोविंद गोविंद गोविंद। अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराह क्षेत्रे वेंकटाचले कल्याणमंडपे भगवते भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् अस्य यजमानस्य अंदरू मी गोत्राన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थम सत्संतान सौभाग्य सिद्ध्यर्थम राजद्वारे राजमुखे सर्व अनुकूल सिद्ध्यर्थम श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सवम् श्री वैखानस भगवच्छास्त्र मार्गेण आचार्य मुखेन अहम कारयिष्ये सर्वं श्री श्रीनिवास अर्पणमस्तु।
श्रीवेङ्कटेशमतिसुन्दरमोहनाङ्गम् श्रीभूमिकान्तमरविन्दतलायताक्षम् प्राणप्रिया परमपङ्कजकम्भुकण्ठम् ब्रह्मेश वन्द्यवरदम् अमृतं भजामि भृग्भद्रिकस्य मरीचमध्ये स्थित्वासने कुसुमये समुदीरयन्तम् श्रीशास्त्रसारमखिलं विखणो मुनीन्द्रं भूयो नमामि भुवनैकगुरुं प्रसन्नं श्रीमते विकनसे नमः भृगुमरीचि अत्रिकस्यपेभ्यो नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य त्वरितभक्ताद्याः पारिषद्याः परश्वतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये सर्वतस्मार्तादिकं कर्मणिखिलं येन सूत्रितम् तस्मै समस्त वेदार्थविदे विकनसे नमः सूत्राणामन्यक्लुप्तानां नेत्रं यच्चस्तरे कृतं सूत्रं वैखान संबन्धे भगवत्कर्मसूचकम् ओं भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्मा भगवत्कर्म करिष्यामि तद्भगवाननुमन्यतां प्राणानायं या अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यञ्चकर्मणि स्तण्डिलपरिधिपरिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धिज्ञाः वाचनाक्यङ्कर्म करिच्छन्नादो निर्विघ्नेन प्रथमा आवाप्यर्थं विश्वक्सेन आराधनाक्यञ्चकर्मणि तरङ्गकरकाराधनं करिष्ये ओं धाराजरप्तशुटमानहेषु दरत्तरिच्च परिपूरितेषु अपोऽभिगृह्णन् प्रतिमादगिष्ये गृह्णामि दत्तागं सुचरकं सुधर्मा निरमा पश्चिमा शिवतमा शान्ता शान्तरमा शुभा शुभतमा पूता पुतनमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः एते शतं वर्णये सहस्रं यज्ञया पाजापितरा पुत्रा तेभ्यो इन्द्रस्य विश्वे देवा अमृतस्तस्य अस्मिन् कुम्भे वर्णमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधनमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जयापतिं शृङ्गकेतं सुपुष्पर्थवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत् आग्नेयो यस्मात् जामहे त्वा विश्वे सदा त्वं महितो न शुम्भो वैराजन्ते धोतन्निधत्तां प्रेष्यामदेशो विबुधानामनादर्यामे सस्तां दनितां दधातु पद्मागारमण्डले वम्बोः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुवायनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जगामावाहयामि सूत्रपति दिगासमेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुवायने नमः सूत्रवत्यै नमः जजाये नमः सूत्रपति दिगासमेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् नान्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां परिसमाप्य च कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनम् ओं भवद्भिर्नज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वात्स्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापति प्रियतां प्रियतां प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधेपदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इंद्रस्य गित्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे चक्षुरा तदं तद्विप्रासो विपुण्यमोजाग्रभागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सनदस्य प्रियं सदे द्रविणोदा वीरपदे मिषन्न द्रविणोधारा आसदे दीर्घमायुः यत्पुण्यं नक्षत्रं तत्पट्कुर्वेदोपव्युषं यदा वै सूर्यमुदेति अथ नक्षत्रं नयति यावदिरत्र सूर्यो गच्छेत् यत्र यहन्यं पश्येत् तावत् कर्वेद यत्कारी स्यात् पुण्याः एव कुरुते ओं भूः अस्य देवदेवस्य भगवतो नारायणस्य सखपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि
ब्रह्माण्डनायकस्य श्री भूनीला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यंजकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रमन्त पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ओं भूः पूर्वोक्तकर्मणि पूर्वोक्तकर्माणाय पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणि स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणि स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणि स्वस्तिर्ध्यास्म हव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधाने हविषा वर्धयन्तः सतञ्जीवेम सततस्य वीराः ओं भूः पूर्वोक्तकर्मणि पूर्वोक्तनिर्माणाय पुण्याहं वृद्धिं भवन्तो भ्रमन्त कर्म ऋध्यतां पुण्याहं वृद्धिं भवन्तो भ्रमन्त कर्म ऋध्यतां पुण्याहं वृद्धिं भवन्तो भ्रमन्त कर्म ऋध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथा महेरणाय चक्षसे यो पश्चिमतमोरसस्तस्य भार्यते हरः विशतिर्ममातरः तस्मा आरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा जनः ओं पवमानस्वर्जनः पवित्रेण विदर्शनिः यः पोदास पुनातमा पुनन्तमा देवजनाः पुनन्तमनबोधय पुनन्त विश्व आयवः जातवेदः पवित्रपद पवित्रेण पुनाहिमा शुक्रेण देवदेत्यद् अग्ने कृत्वा क्रतुकुम्रणु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे भाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागात् यस्यै बक्वेस्तनवो वेदपृष्ठाः तया मदन्तस्सदमार्येष वयज्ञस्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मापुनात् द्वादः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसावयोभिः अर्धावरी यज्ञये मापुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पापमानी दध्येति ऋषिभिः संभृतगुं रसं सर्वगुं सपूतमस्यादि सुदितं मातरिश्वना पापमानीर्यो अध्येति ऋषिभिः संभृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पापमानी स्वस्त्यजनीः सुदुःखा हि पयस्वतीः ऋषिभिः संभृतोरसः ब्राह्मणेष्वमृतगुं हितं पापमानीर्तिशन्तुनः इमल्लोकमथो अमुं कामान् समर्थयन्तुनः देवैर्देवैः समाभृताः पापमानी स्वस्त्यजनीः सुदुःखा हि घृतश्चितः ऋषिभिः संभृतोरसः ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तुमा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सहमापुनात् सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रमुरणाभिपुनात्मा जातवेदा मूर्तिकिन्त्यापुनात् तच्छंयोरावृणीमहे गादिं यज्ञाय गादिं यज्ञपदये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शृण्णो अस्तुद्विपदे सञ्चतुष्पदे ओं शान्ति शान्ति शान्तिः प्रात्यां दिशि देवार्त्वजो मार्तिकिन्तां दक्षिणायां दिशि मासाः पितरो मार्तिकिन्तां प्रनीत्यां दिशि गृहाः पशवो मार्तिकिन्तां मदेत्यां दिश्याप वोषधयो वनस्पतयो मार्तिकिन्तां मूर्ध्वायां दिशि दिग्नः संवत्सरो यज्ञपदर्मार्तिकिन्तां मदोधराधरैर्नागेभ्यो मार्तिकिन्ताम् वास्तोष्पदे प्रदजानी कस्मान् स्वावेशो अनमीवो भमानः यत्वे महे प्रतिरुन्नोचिषस्वशिन्दये धिद्विपदे सञ्चतुष्पदे वास्तोष्पदे शक्मया सकुं सदा ते सक्षीमहिरन्मया गातुमत्या आवह क्षेमवतयो ये वरन्नो यूयं पात स्वस्तिभिः सदा नः तमीवः वास्तोष्पदे विश्वारूपाण्याविशन् सखा सुसेवयेथिनः अनोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्यरिन्तोः समकृतं वस्यति वीतशोको धातुप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्त वरुणाय नमः विश्वक्सेनाय नमः पुनःपादर्घ्याचमनीयं समर्पयामि यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
पूर्भवस्वरामस्य देवदेवस्य भगवतो नारायणस्य सर्गपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणि प्रतिसरबन्धनदेवताराधनं करिष्ये ॐ यमर्पयन्ति मनयो हविर्योजो हि डानिर्बधा विराजन्ने सम्मयदोषायस्यादनाग्निविपणानि वदन्तु ॐ श्रीसमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्राधिष्ठानदेवताभ्यो नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यदेतरनर्वणाः स्वस्ति पूषा असुरो दधातन स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुमपप्रभामहे सोमं स्वस्ति भवानस्य यस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवावन्त्रभव स्वस्तये स्वस्ति नो रुद्रः पात्वं हासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति बन्धामनुचरेम सूर्याचन्द्रमसा विवा पुनर्दधदाग्नादाजानता सङ्गामे महि स्वस्त्यजानन्तार्क्षमरिष्टनेमिं महद्भूतं वाक्यसं देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहद्यशोनावामिवारोहेम अम्भोमुचा माङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनासा चतार्क्ष्यं प्रयातमानिशरणं प्रपद्ये स्वस्तिहं बाधेष्वभायन्न अस्तु शुभागुं शुभाम्
वासुदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिरासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यकर्मणि औपासनाग्नौ अग्निप्रतिष्ठापनं करिष्ये येतोऽन्विन्द्रमस्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आशीर्वान् ममक्ते इन्द्रशुद्धो न आगहि शुद्धशुद्धाभिरोधिमिः शुद्धोर्यं निधार्य शुद्धो ममत्तिशोम्यः इन्द्रशुद्धो हिनोर्यं शुद्धो रत्नानि दाशुते शुद्धो वृत्राणि जक्तसे शुद्धो वाजं शिराशसे मय्यासेरस्तु मय देवहोतिः दैव्याहोता रावणहन्तपूर्वेरिष्टास्यामधर्वा सुमीराः मह्यं युदन्तमजान हव्याकोतिः सत्यामनसो मे अस्तु ये नो मानिकाङ्कतमच्चनाहं विश्वे देवासो अधिभोजदा मे देवी षडर्वेर्णकृणोत विश्वे देवास यहवीर्यद्धं माहास्महि प्रतिगामातनोभिर्मारधामत्विषते सोमराजन् जातवेदो भुवनस्य रेतयः सञ्जतपसो यद्यनिष्यते अग्निमश्वत्थादरि हव्यवाहकं शमी गर्भाञ्जनगिन्योमयो भूः घृतप्रदीको कृतयो निरग्निकृते समिद्धोक्तमस्यान्नं घृतप्रशस्त्वादरितो वहन्ति घृतं पिबन् शिगिदाजिक्षिदेवाने अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुमा ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विधीमतः सुरुचो वेन आवः सबुद्धया पपमा अस्य विष्टा सदश्चयो नमसतश्चिवः ॐ भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनं सोमोधेनुकं सोमो अर्वन्तभाषकं सोमो वीरङ्कर्मण्यन्तरात् साधन्यं विदत्यकं सभेकं तस्त्रपणं ज्योतिरास तस्मै ॐ भूस्वममावाहयामि ॐ भवर्यज्ञाङ्कमावाहयामि ओगुं सुपरिन्दमावाहयामि ओम भूर्भुवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्पन्नाकस्य पृष्ठे यजमानस्तु तप्तऋषीणागं सुहृदां गित्रलोकस्तत्रेमं यज्ञं यजमानं च धेः ओम प्रोक्ष्या सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्पन्नाकस्य पृष्ठे यजमानस्तु सप्तऋषीणागं सुहृदां गित्रलोकस्तत्रेमं यज्ञं यजमानं च धेः ओम प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो जिग्नये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो जिग्नस्य पावने स्तः परुषरस पवित्रे स्तो वैष्णव्यो देवसविदप्रसवमनात्वच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिरापो देवीरग्रे भवो अग्रे गवोग्रयमं यज्ञं न यदाग्रे यज्ञपतिन्धत्त युष्मानिन्द्रो वृणीतपुत्रतूर्ये यूयमिन्द्रमवृणीर्धं वृत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मण्णवप्रणेष्यामि यजमानवादं यच्छा मानोस्तु सप्तऋषीणागं सुहृदां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओम प्रणया सोमाव प्रणेष्यामि यजमानवाचं यच्छा प्रणयज्ञं देवतावर्धयित्पन्नाकस्य पृष्ठे यजमानोस्तु सप्तऋषीणागं सुहृदां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओम प्रणया प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतावाहयामि रुद्राणावाहयामि आपावोपस्पृश्या श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अस्तिनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिरिष्टनिर्वामि ब्रह्मणेरिष्टनिर्वामि इन्द्रायरिष्टनिर्वामि अग्नयेरिष्टनिर्वामि सोमायरिष्टनिर्वामि अग्नयेरिष्टनिर्वामि सोमायरिष्टनिर्वामि अग्निशोमाभ्यां रिष्टनिर्वामि प्रजापतिरिष्टनिर्वामि ब्रह्मणेरिष्टनिर्वामि इन्द्रायरिष्टनिर्वामि वशुभ्योरिष्टनिर्वामि मरुद्भ्योरिष्टनिर्वामि रुद्रेभ्योरिष्टं निर्ववामि अपवपस्पृश्या श्रीमहाविष्णवेरिष्टं निर्ववामि बृहस्पतिरिष्टं निर्ववामि मित्रायरिष्टं निर्ववामि वरुणायरिष्टं निर्ववामि आदित्येभ्योरिष्टं निर्ववामि अस्मिभ्यामिष्टं निर्ववामि पूष्णेरिष्टं निर्ववामि कक्षागिरिष्टं निर्ववामि कक्षदेवता सोमागिरिष्टं निर्ववामि औपासनयज्ञागिरिष्टं निर्ववामि यज्ञदेवता विश्वेभ्यो देवेभ्योरिष्टं निर्ववामि सर्वदेवेभ्योरिष्टं निर्ववामि आद्यं तृप्यथिसृजामि चरुं तृप्यथिसृजामि अग्ने द्योतिरसि समितिषि स्वाहा अमृतमसि वारुणमसि अन्तरितकं रक्षोऽन्तरिता अनातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अनातयः चित्तदिस्थापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा देवस्वादिपदापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वा अभ्यर्च्य अक्षत आज्य
चरुभिः इमामेकनिष्ठगाधैरवस्सन्त्वेकाच शतं च सहस्रं च आयुतं च नियतं च प्रयतं च अर्पतं च न्यर्पतं च समत्रश्च मध्यं च अन्तश्च परार्तश्च इमामेकनिष्ठगाधैरवस्सन्त् इन्द्राय नमः अग्नये नमः यमाय नमः निरुदये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोजसे नमः जराप्रभवे नमः विसर्पणे नमः वैश्वानराय नमः जातवेदसे नमः अदिते नमन्यस्व अनुमते नमन्यस्व सरस्वते नमन्यस्व देवसवितप्रसुवा षष्टिशतसहस्राण्यगितमक्षयमर्पदमानज अयन्त यत्न आत्मा जातवेदस्ते नेभ्यस्ववर्तस्वजेद्वर्तगिरास्मान् प्रजगा पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधाय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यागु स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा आपावोपस्पृश्या श्री महाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा शुभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवता सोमाय स्वाहा औपासन यज्ञाय स्वाहा यज्ञदेवता विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिकार्या ओं भू स्वाहा ओं भव स्वाहा भोगुं सुभ स्वाहा ओं भूर्भुव सुभ स्वाहा अदितेन्ममग्स्ताः अनुमतेन्ममग्स्ताः सरस्वतेन्ममग्स्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमद्खिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यक्रमणि औपासनाग्नु आधारान्ते स्वर मंत्र अक्षर क्रिया दोष प्रायश्चित्तार्थं मतो देवादि षट्वैष्णवहोमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवित प्रसवा ओम अतो देवा अवन्तनो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विक्रमे त्रेधा नदधेवतं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतो प्रदानि पुष्पशे इंद्रस्य गित्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवे विचक्षुरातर्ग स्वाहा तद्विप्रासोऽपि पण्यमो जाग्रवागं सस्यमिन्धरे विष्णोर्यत्रमं पदक स्वाहा ओं भू स्वाहा ओं भव स्वाहा भोगुं सुभ स्वाहा ओं भूर्भुवः सुभ स्वाहा अदितेन्ममग्स्ताः अनुमतेन्ममग्स्ताः सरस्वतेन्ममग्स्ताः देवसमितप्रासामीः अतडु लक्ष्मीकान्तुडन्नियु नొసగుగాక అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక మోదముతోనొక మాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక మోదముతోనొక మాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక ఆదిమూలమగు హరి ఆతుమ సేవించక ఆదిమూలమగు హరి ఆతుమ సేవించక ఏ దైవములగన్నానేమి సెలవు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక ఇతరుల వేడుకొంటేనేమి గలదు అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక
తల్లి భుజించిన వెల్ల తగు గర్భము శిశువుకు ఎల్లగాగ పరిణామమిచ్చుగాక. తల్లి భుజించిన వెల్ల తగు గర్భము శిశువుకు ఎల్లగాగ పరిణామమిచ్చుగాక. బుల్లము లోపలి హరికొసగని పూజలెల్లా, బుల్లము లోపలి హరికొసగని పూజలెల్లా, వెల్లి చింత పంటి వల్లే వృధా వృధా. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక, ఇతరుల వేడుకొంటేనేమి గలదు. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. विखनसे नमः। अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रयमाणस्य महाजलोकस्य मध्ये परिभ्रममाणानामनेककोटिब्रह्माण्डानां एकदमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कारमहदव्यक्ताख्य सप्तावरणैरावृते अस्मिन् महदि ब्रह्माण्डे आधारशक्तिश्रीवराहकूर्मानन्ताष्टदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानां ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफलामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामनकुमुदाञ्जनपुष्पदन्त सार्वभौम सुप्रदीकाख्य अष्टदिक्तण्डि शुण्डादण्डोत्तम्भिदे अमरापदे तेजोपदे संयमने रक्षोपदे सिन्धुपदे गन्धवत्यलकापदे यशोपदेत्यष्टदेवपुने विराजिते इन्द्राग्नियमनिर्वर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकालोकाचलबलगिते लवणेक्षुसुरासर्पितक्षेरसुप्तोदकाख्य सप्तार्णवपरिवृते जम्भूप्लक्ष कुशक्रौञ्च शाकशाल्मलि पुष्पराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसख्य अदृक्षद्विन्ध्यवारयात्राख्य सप्तकुलपर्वत विराजिते भारतकिम्पुरुषहारी रावतपत्रास्वकेतुकमालक हिरण्यकरमणकगुरुवरशाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकशेरुदाम्रकभस्तिपुन्नाकगन्धर्व सौम्यवर्णभरताख्य नवखण्डानां मध्ये भरतखण्डे मम अनेकजन्मसु यः जन्म निचायेतत् क्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेशुरहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्धं दश पूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधामातपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तले सूर्यमण्डलपर्यन्तं कृतराशेर्वर्षसहस्रापशाने एकैकतरापकर्षणक्रमेण सर्वरास्यपकर्षण संहितकाले श्रीहरिलोके निवाससित्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्राप्तोर्यामसान्तपनवाजपेयपुण्डरीकाश्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चापदार स्वरूपस्य श्री भूनीला समेत श्री श्रीनिवास स्वामिनः श्री विखनोमणीन्द्रमदानसारविर्भृक्वादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्य महर्षिभिः ऋक्तगुह्य धर्मपुराण इतिहास कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रशार्ङ्गकौमोदकी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस भगवतशास्त्रोक्तमार्गेण आङ्गीरसभारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह विभव अन्तर्यामि अर्चावतार रूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीरसभारहस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूषस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणोख्यातिवशात् उत्पत्तिस्थितिलयकारणभूषस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय
ఆంగీరస బారహస్పత్య భారద్వాజత్రకారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవత నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజత్రకారుషేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోభే శోభితాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినౌ శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ऋग्यजस्सामा धर्मण सकल वेदाध्यायिनी भार्गवत्स्यमन आप्नमान उर्ववेदल मंजारुषेय प्रवरान्विता भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगोः संकल्पतनयां उत्तर फल्गुनी नक्षत्रे कन्या रासु जातायां श्री श्रीदेवी नाम्नीमिमां कन्यां दास्यामि ऋग्यजस्सामा धर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रकारुषेय प्रवरान्विता काश्यपसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसेवित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहु श्यामलांगीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासु जातायां श्री भूदेवी नाम्नीमिमां कन्यां दास्यामि कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजिगीर्षया कन्यां सालंकृतां साध्वीं सुशीलाय सुमेधसेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु
प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त पानहस्ते कुरुता अथः सीता सावित्री माङ्गल्यं तन्तुना नेना लोकरक्षकहेतवे कंठे बध्नामि सुभगे साजीव शरदः शतम्। श्रीदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्त अस्तु। ओम प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृज्यन्त तान् हस्ते कुरुता अथः सीता सावित्री माङ्गल्यं तन्तुना नेना लोकरक्षकहेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयम्। भूदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्त अस्तु। చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమించగలమా చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమించగలమా చూచి చూచి నీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమించగలమా श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यक्रमणे औपासनाग्नो प्रधान होमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसमित प्रसुभा ओम अग्निदेत प्रथमो देवतानागं सोऽस्य प्रजामञ्जनमृत्यभाषात् तदयकं राजावरणो मन्यधाम यथे यक्स्त्रे पौत्रमकन्नरोधात् स्वाहा इमं मे वरुणस्वृति हवमत्याज वरुणय तामवस्यराजके स्वाहा तत्त्वाजामि ब्रह्मणा वन्दमानसदाशास्ते गिरमानो हविर्भिः अहेडमानो वरणे हवोदृशकं समान आयु प्रमोषि स्वाहा तन्नो अग्ने वृणस्य विद्वान् देवस्य हेणो वजासकीष्ठाः यजिष्ठो वह्नितमस्सोषडानो विश्वान् द्वेषागं सिप्रममध्यस्मत् स्वाहा सत्वन्नो अग्ने मम भवोदेनेदिष्टो अस्यावशतो व्यष्टौ अपयक्ष्मणो वर्णकं मृडानो वेहिमृडीकं सहवो नयेधि स्वाहा त्वमग्ने अजास्यासन् मनसा हितः अजासन् हव्यमोहिते यानो देहिमहेषडग् स्वाहा ॐ भू स्वाहा ॐ भव स्वाहा ॐ सुभ स्वाहा ओम भूर्भुवस्सुवः स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमित प्रासामीः
अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे औपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्व अनमदेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुमा इमान् लाजानामित्यभिहार्या ॐ इमान् लाजानामपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ते दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधेनागुं रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृतागुम् अनु विश्वाबुधत्वया वयन्धारा बुदन्या इव अतिगाहे महिद्विषः इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधेनागुं रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृतागुम् अनु विश्वाबुधत्वया वयन्धारा बुदन्या इव अतिगाहे महिद्विषः ओम भूस्वाहा ओम भवस्वाहा ओम स्वस्वाहा ओम भूर्भवस्वस्वाहा अदितेन्वमग्रस्ताः अन्मदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य सर्गपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे उपासनाग्नौ सर्वप्रायश्चित्तार्थम् अतो देवादिषट्वैष्टमहोमं होष्ये अदितेन मन्यस्व अन्मदेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुभा ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधा नदधे पदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतगतो वृदानि पुष्पशे इन्द्रस्य गित्यस्य घा स्वाहा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिमेव चक्षुणादर् स्वाहा तद्विप्रासोऽपि पञ्चमोजाग्रभागं सस्यमिन्धरे विष्णोर्यत्र मम पदग् स्वाहा ओम भूस्वाहा ओम भवस्वाहा ओम स्वस्वाहा ओम भूर्भवस्वस्वाहा अदितेन्वमग्रस्ताः अन्मदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे औपासनाग्नौ कर्मसात्पुण्यार्थम् उपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्व अन्मदेन मन्यस्व सरस्वतेन मन्यस्व देवसमितः प्रसुभा यदस्य कर्मणोत्तिरेदजं यद्वान्योनमिहाकरम् अग्निष्टस्विष्टकृतान् सर्वग्स्विष्टकं सुहृदं करोतु स्वाहा अग्नये स्विष्टकृते दुहृदाहुतेनां कामानाकं समर्थगित्रे स्वाहा अग्नये स्वाहा अग्नये नाराय स्वाहा अग्नये नमदये स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्य स्वाहा सर्वाभ्यो देवताभ्य स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नये स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा जन्म आत्मनोमिन्दाभूतग्निस्तत्पुनरः जातवेदाभिदर्शन स्वाहा पुनरग्निश्चक्षुर्धातुरिन्द्रो बृहत्पतिः पुनर्मे अस्मिनायुवं चक्षुराधत्तमक्षो स्वाहा इष्टेभ्य स्वाहा वषडनिष्टेभ्य स्वाहा भेषदन्तरिक्यै स्वाहा स्कृत्यै स्वाहा दौराध्यै स्वाहा दैवीभ्य स्वाहा तनूभ्य स्वाहा अर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येधोऽस्येति क्षेमहि स्वाहा समितशतेजोषितेजो मयधेः स्वाहा यमस्य धीमहि मृत्योर्मे बाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे बाहि स्वाहा सोमस्य धीमहि चित्तं मे बाहि स्वाहा वायोर्धीमहि प्राणान्मे बाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे बाहि स्वाहा सप्तदे अग्ने समितः सप्तरिक्मा सप्तऋषिः सप्तधाम प्रजानि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयो नीरापनस्त्वा कृतेन स्वाहा तथान विद्वान् निष्ठुभृतेन पूर्णमाहुतिञ्जुहोमि मनसा प्रजापतये स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं जोर्भुक्तं पृथिवीभुक्तं वोषाधि वनस्पतिगन्धर्वाप्सुश्चैव भुक्तं अग्निर्जेनं वेदिर्जेनं द्योर्जेनं पृथिवी जीर्णं वोषाधि वनस्पतिगन्धर्वाप्सरसश्चैव जीर्णं समन्दाम्बरिहरहविषा घृतेन समादित्येन वसुभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरुक्तां दिव्यं नभो गच्छतु यत् स्वाहा
ఆద్యశేషం ఇంద్రాయ జహామి స్వాహా అగ్నిస్తృప్యదో వేదస్తృప్యదో జ్యోస్తృప్యదో పృథివీతృప్యదో బ్రహ్మాద్యాస్తృప్యంతాం ఓషాధి వనస్పతి గంధర్వాప్తరశ్చేవతృప్యంతాం మే దక్షిణపితృప్యతామః ప్రపితామహాశ్చాక్షయ్యమస్తు తృప్యంతాం అదితేన్మముక్స్తాః అణవదేన్మముక్స్తాః సరస్వదేన్మముక్స్తాః దేవసమిత ప్రాసామీః ఆవాహన దేవతాభ్యో నమః యదా సుఖం యదా స్థానం ప్రవేశగామి పవిత్రమసి పవిత్రం మే భూయాత్ స్వాహా స్వాహా సదసి సన్మే భూయాత్ స్వాహా సర్వమసి సర్వం మే భూయాత్ స్వాహా అక్షితమసి మామేక్ష్యేష్ఠాః వరిశిష్టాకపరేష్టో గ్రహ్మజో అపావధీన్ త్వేషం వచో అపావధీక స్వాహా ఊర్ధ్వం యజ్ఞం నకితం మాజీత్వర్ధమత్ర నమేధామష్మం పృథివ్యా దివో వా విష్ణవతమా పృథివ్యా స్వాహా పశ్చిమదః పరిధిమపనయా దక్షిణదః పరిధిమపనయా ఉత్తరదః పరిధిమపనయా పశ్చిమదో విష్ణో సదనమసి దక్షిణదో విష్ణో సదనమసి उत्तरदो विष्णो सदनमसि प्राच्यां विष्णो सदनमसि सर्वानन्यान् प्रसमुख्या ग्रन्थीन् विस्तृत्य अर्भिः प्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधयो मरुतां पुरुषदयस्तदिवं गच्छततो नो वृष्टिमेधयः स्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम् भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निमार्तयो भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषाम् दीर्घायुष्याय बलाय शताय शतं च वर्चसे त्रयायुषाम् आपोहिष्टामयो भवस्तानमोर्गेस्तस्य भार्गदेहनः विशतेर्म मातरः तस्मा आरङ्गमामवो यस्य क्षया जजन्वधः आपो जनयधा चनः यत्तेऽग्ने तेजस्तेनाहं तेजस्वी भूयासं यत्तेऽग्ने वर्चस्तेनाहं वर्चस्वी भूयासं यत्तेऽग्ने हरस्तेनाहं हरस्वी भूयासं मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधात मयि मेधा मयि प्रजां मयिन्द्रयन्द्रयन् दधात मयि मेधा मयि प्रजा मयि सूर्योऽभ्राजो दधात् मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुतासनाय कृन्तमया देव परिपूर्णं तदस्तने प्रायश्चित्तानि शेषानि होमकर्मात्मकानि मयि तानि शेषापशेषाणां कृष्णानुस्मरणं ब्रह्मकायेन वाजामनसेन्द्रियैर्वा मध्यात्मना वा प्रकृते स्वभावात् करोमि यत्सकलं परस्मै नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनः समर्पयामि ब्रह्मणे नमः सोमाय नमः यथा स्थानं प्रवेशयामि अग्निपुरुषाय नमः पुनः समर्पयामि अग्निपुरुषाय नमः गुडोपहारं निवेदयामि आज्योपहारं निवेदयामि अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరు